Hare Krishna. We are learning Srimad Bhagavatam. We have completed 4 cantos. Today we will start the 5th canto, important shlokas, the creative impetus. In this chapter 5, Lord Rishabhadeva's teaching to his sons. First shloka which we learn is 5.5.1. Repeat after me. Rishabha uvacha. ऋषभ उवाच न अयम् नायं देहः देहः देहभाजाम् देहभाजां नृलोके नृलोके कष्टान् कामान् अर्हते विद्भुजाम् ये तपः दिव्यम् दिव्यं पुत्रकाः पुत्रकाः येन तत्त्वम् तत्त्वं शुद्धये शुद्धये यस्मात् ब्रह्म सौख्यम् ब्रह्मसौख्यं तु अनन्तम् तु अनन्तम् पूरा श्लोक आई एम सॉरी लाइन बाय लाइन नायम देहो देह भाजाम नृलोके कष्टान कामान अर्हते विद्वुजाम ये कष्टान् कामान् अर्हते विद्वुजां ये तपो दिव्यं पुत्रका येन सत्वम् तपो दिव्यं पुत्रकायेन सत्वं शुद्धेद यस्मात् ब्रह्म सौख्यम त्वनन्तम् ब्रह्मसौख्यं दो लाइन नायम देहो देह भाजाम नृलोके कष्टान कामान अर्हते विद्भुजाम ये नायं देहो देहभाजां लोके कष्टान् कामान् अर्हते विद्वुजां ये तपो दिव्यं पुत्रका येन सत्वं शुद्धेद यस्मात् ब्रह्म सौख्यम त्वनन्तम् तपो दिव्यं कायेन ब्रह्मसौख्यं पूरा श्लोक नायम देहो देह भाजाम नृलोके कष्टान कामान अर्हते विद्भुजाम ये तपो दिव्यं पुत्रका येन सत्वं शुद्धेद यस्मात् ब्रह्म सौख्यम त्वनन्तम् नायं देहो लोके कष्टान् कामान् अर्हते विद्वुजां ये तपो दिव्यं पुत्रकायेन ब्रह्मसौख्यं ट्रांसलेशन देखेंगे Lord Rishabhadeva told his sons, my dear boys, of all the living entities who have accepted material bodies in this world, one who has been awarded this human form should not work hard
day and night simply for sense gratification, which is available even for dogs and hogs that eat stool. One should engage in penance and austerity to attain the divine position of devotional service. By such activity, one's heart is purified, and when one attains this position, he attains eternal blissful life, which is transcendental to material happiness and which continues forever. सुनने सीखेंगे 5.5.1 ऋषभ उवा ऋषभ ऋषभो ऋषभ उवाच ऋषभोवाच नायं देहो देहभाजां नृलोके नायं देहो देहभाजानलोके नायं देहो देहभाजां नृलोके नायं देहो देहभाजानलोके कष्टान् कामान् अर्हते विद्भुजां ये कष्टान् कामानर्हते विद्भुजां ये कष्टान् कामान् अर्हते विद्भुजां ये कष्टान् कामानर्हते विद्भुजां ये तपो दिव्यं पुत्रकायेन सत्वम् तपो दिव्यं पुत्रकायेन सत्वम् तपो दिव्यं पुत्रकायेन सत्वम् तपो दिव्यं पुत्रकायेन सत्वम् शुद्ध्येद् अयस्मात् ब्रह्म सौख्यं त्वनन्तम् शुद्ध्येद्यस्मात् ब्रह्म सौख्यं त्वनन्तम् दो लाइन नायं देहो देहभाजां नृलोके कष्टान् कामान् अर्हते विद्भुजां ये नायं देहो देहभाजान् कामान् अर्हते नायं देहो देहभाजां नृलोके कष्टान् कामान् अर्हते विद्भुजां ये नायं देहो देहभाजान् कष्टान् कामान् तपो दिव्यं पुत्रकायेन सत्वं शुद्ध्येद्यस्मात् ब्रह्म सौख्यं त्वनन्तम् तपो दिव्यं पुत्रकायेन सत्वम् ब्रह्मसौख्यं त्वनन्तम् तपो दिव्यं पुत्रकायेन सत्वं शुद्ध्येद्यस्मात् ब्रह्म सौख्यं त्वनन्तम् तपो दिव्यं पुत्रकायेन सत्वम् ब्रह्मसौख्यं त्वनन्तम् पूरा श्लोक ऋषभ उवाच नायं देहो देहभाजां नृलोके कष्टान् कामान् अर्हते विद्भुजां ये तपो दिव्यं पुत्रकायेन सत्वं
शुद्धेद्यस्मात् ब्रह्म सौख्यं त्वनन्तम् नायं नायं देवो देवो देहभाजं कामान् अर्हते विदधे तपो दिव्यं दिव्यं पुत्रकायेन पुत्रकायेन तस्मात् ब्रह्म ब्रह्मसौख्यं सौख्यम् अनन्तम् One more time. ऋषभ उवाच नायं देहो देहभाजां नृलोके कष्टान् कामान् अर्हते विद्भुजां ये तपो दिव्यं पुत्रकायेन सत्वं शुद्धेद्यस्मात् ब्रह्म सौख्यं त्वनन्तम् नायं देवो देहभाजां नृलोके कष्टान् कामान् अर्हते विद्भुजां तान् कामान् तपो दिव्यं पुत्रकायेन सत्ये ओ दिव्यं पुत्रकायेन सन्तम् एतस्मात् ब्रह्म सौख्यं त्वनन्तम्। Next verse 5.5.2 महत् सेवां सेवां द्वारम् द्वारम् आहुः विमुक्तेः तमः द्वारम् योषितां संगी संगम महान्तः ते समचित्ताः प्रशान्ताः विमन्यवः सुहृदः साधवः ये लाइन बाय लाइन ये श्लोका सीखें। महत् सेवां द्वारम् आहुर्विमुक्तेः तमोद्वारं योषितां संगी संगम संगम महान्तस्ते समचित्ता प्रशान्ताः विमन्यव सुहृद साधवो ये लाइन महत् सेवां द्वारम् आहुर्विमुक्तेः तमोद्वारं योषितां संगी संगम महान्तस्ते समचित्ता प्रशान्ताः विमन्यव सुहृद साधवो ये पूरा श्लोक महत् सेवां द्वारम् आहुर्विमुक्तेः
तमोद्वारं योषितां संगिसंगम महान्तस्ते समचित्ता प्रशान्ताः विमन्यव सुहृद साधवो ये महत्सेवाद्वारमाहुर्विमुक्ते तमोद्वारं योषितां महान्तस्ते समचित्ताः विमन्यवः साधवो ये। ट्रांसलेशन देखेंगे। One can attain the path of liberation from material bondage only by rendering service to highly advanced spiritual personalities. These personalities are impersonalists and devotees. Whether one wants to merge into the Lord's existence or wants to associate with the personality of Godhead, one should render service to the Mahatmas. For those who are not interested in such activities, who associate with people fond of women and sex, the path to hell is wide open. The Mahatmas are equipoised. They do not see any difference between one living entity and another. They are very peaceful and are fully engaged in devotional service. They are devoid of anger and they work for the benefit of everyone. They do not behave in any abominable way. Such people are known as Mahatmas. Line by line, tune me second. Mahatsevam dvaramahurvimuktehe Mahatsevam dvaramahurvimuktehe Tamodvaram yoshitam sangisangam योषितां संगिसंगम् Tamodvaram yoshitam sangisangam तमोद्वारं योषितां संगिसंगम् Mahantaste samachitta prashantaha Mahantaste samachitta prashantaha Manjava suhrada sadhavo ye Vimanyava suhrada sadhavo ye Two lines. Mahatsevam dvaramahurvimuktehe tamodvaram yoshitam sangisangam Mahatsevam dvaramahurvimuktehe tamodvaram yoshitam sangisangam Mahantaste samachitta prashantaha Vimanyava suhrada
साधवो ये महान्तस्ते समप्रशान्तः मन्यवस्मृतसाधवो ये साधवो ये महान्तस्ते समचित्ता प्रशान्ताः विमन्यवः सुहृदः साधवो ये महोद्वारं विमन्यवः योषितां साधवो ये पुरश्लोक महत्सेवां द्वारमाहुर्विमुक्तेः तमोद्वारं योषितां सङ्गिसङ्गम् महान्तस्ते समचित्ता प्रशान्ताः विमन्यवः सुहृदः साधवो ये महोद्वारं योषितां सङ्गिसङ्गं साधवो ये One more time. महत्सेवां द्वारमाहुर्विमुक्तेः तमोद्वारं योषितां सङ्गिसङ्गम् महान्तस्ते समचित्ता प्रशान्ताः विमन्यवः सुहृदः साधवो ये सेवां द्वारं महान्तस्ते समचित्ता प्रशान्ताः साधवो ये आज सीखा हुआ 5th कैंटो से 2 श्लोक सीखे हैं, उसका पारायण होगा सिर्फ सुनना। 5.5.1 ऋषभ उवाच नायं देहो देहभाजां नृलोके कष्टान् कामान् अर्हते विद्भुजां ये तपो दिव्यं पुत्रकायेन सत्वं शुद्ध्येद्यस्मात् ब्रह्म सौख्यं त्वनन्तम् 5.5.2 महत्सेवां द्वारमाहुर्विमुक्तेः तमोद्वारं योषितां सङ्गिसङ्गम् महान्तस्ते समचित्ता प्रशान्ताः विमन्यवः सुहृदः साधवो ये रिपीट आफ्टर मी हरे कृष्णा कृष्णा कृष्ण कृष्ण हरे हरे कृष्ण कृष्ण हरे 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 राम हरे राम हरे राम हरे राम राम हरे हरे राम राम हरे हरे